सर्पसूक्तम्। ॐ ब्रह्मलोके च ये सर्पाः शेषनागपुरोगमाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पास्तक्षक प्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। सर्पसत्रे च ये सर्पाः आस्तिकेन च रक्षिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। प्रलये चैव ये सर्पाः कर्कोटप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यं समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ये सर्पाः पर्वतीर्थेषु दरीसन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ग्रामे वा यदि वारण्ये ये सर्पाः प्रचरन्ति नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रसातले च ये सर्पाः अनन्ताद्या महाबलाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ॐ ब्रह्मलोके च ये सर्पाः शेषनागपुरोगमाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पास्तक्षक प्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। सर्पसत्रे च ये सर्पाः आस्तिकेन च रक्षिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। प्रलये चैव ये सर्पाः कर्कोटप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यं समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ये सर्पाः पर्वतीर्थेषु दरीसन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ग्रामे वा यदि वारण्ये ये सर्पाः प्रचरन्ति नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रसातले च ये सर्पाः अनन्ताद्या महाबलाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ॐ ब्रह्मलोके च ये सर्पाः शेषनागपुरोगमाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पास्तक्षक प्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। सर्पसत्रे च ये सर्पाः आस्तिकेन च रक्षिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। प्रलये चैव ये सर्पाः कर्कोटप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यं समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ये सर्पाः पर्वतीर्थेषु दरीसन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ग्रामे वा यदि वारण्ये ये सर्पाः प्रचरन्ति नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रसातले च ये सर्पाः अनन्ताद्या महाबलाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ॐ ब्रह्मलोके च ये सर्पाः शेषनागपुरोगमाः
नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये, नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पास्तक्षक प्रमुखास्तथा, नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे स्वर्गं ये च समाश्रिताः, नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। सर्पसत्रे च ये सर्पाः आस्तिकेन च रक्षिताः, नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। प्रलये चैव ये सर्पाः कर्कोट प्रमुखाश्च ये, नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः, नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ये सर्पाः पर्वतीर्थेषु दरीसन्धिषु संस्थिताः, नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ग्रामे वा यदि वारण्ये ये सर्पाः प्रचरन्ति हि, नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रसातले च ये सर्पा अनन्ताद्या महाबलाः, नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ॐ ब्रह्मलोके च ये सर्पाः शेषनागपुरोगमाः, नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये, नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पास्तक्षक प्रमुखास्तथा, नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे स्वर्गं ये च समाश्रिताः, नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। सर्पसत्रे च ये सर्पाः आस्तिकेन च रक्षिताः, नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। प्रलये चैव ये सर्पाः कर्कोट प्रमुखाश्च ये, नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः, नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ये सर्पाः पर्वतीर्थेषु दरीसन्धिषु संस्थिताः, नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ग्रामे वा यदि वारण्ये ये सर्पाः प्रचरन्ति हि, नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रसातले च ये सर्पा अनन्ताद्या महाबलाः, नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ॐ ब्रह्मलोके च ये सर्पाः शेषनागपुरोगमाः, नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये, नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पास्तक्षक प्रमुखास्तथा, नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे स्वर्गं ये च समाश्रिताः, नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। सर्पसत्रे च ये सर्पाः आस्तिकेन च रक्षिताः, नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। प्रलये चैव ये सर्पाः कर्कोट प्रमुखाश्च ये, नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः, नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ये सर्पाः पर्वतीर्थेषु दरीसन्धिषु संस्थिताः, नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ग्रामे वा यदि वारण्ये ये सर्पाः प्रचरन्ति हि, नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रसातले च ये सर्पा अनन्ताद्या महाबलाः, नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ॐ ब्रह्मलोके च ये सर्पाः शेषनागपुरोगमाः, नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पाः
वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा रुद्रलोके च ये सर्पास्तक्षक प्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा खाण्डवस्य तथा दाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पसत्रे च ये सर्पाः आस्तिकेन च रक्षिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा प्रलये चैव ये सर्पाः कर्कोटप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा ये सर्पाः पर्वतीर्थेषु दरीसन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा ग्रामे वा यदि वारण्ये ये सर्पाः प्रचरन्ति हि नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा रसातले च ये सर्पा अनन्ताद्या महाबलाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा ॐ ब्रह्मलोके च ये सर्पाः शेषनागपुरोगमाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा रुद्रलोके च ये सर्पास्तक्षक प्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा खाण्डवस्य तथा दाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पसत्रे च ये सर्पाः आस्तिकेन च रक्षिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा प्रलये चैव ये सर्पाः कर्कोटप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा ये सर्पाः पर्वतीर्थेषु दरीसन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा ग्रामे वा यदि वारण्ये ये सर्पाः प्रचरन्ति हि नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा रसातले च ये सर्पा अनन्ताद्या महाबलाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा ॐ ब्रह्मलोके च ये सर्पाः शेषनागपुरोगमाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा रुद्रलोके च ये सर्पास्तक्षक प्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा खाण्डवस्य तथा दाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पसत्रे च ये सर्पाः आस्तिकेन च रक्षिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा प्रलये चैव ये सर्पाः कर्कोटप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा ये सर्पाः पर्वतीर्थेषु दरीसन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा ग्रामे वा यदि वारण्ये ये सर्पाः प्रचरन्ति हि नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा रसातले च ये सर्पा अनन्ताद्या महाबलाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा ॐ ब्रह्मलोके च ये सर्पाः शेषनागपुरोगमाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा
रुद्रलोके च ये सर्पास्तक्षक प्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा खाण्डवस्य तथा दाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पसत्रे च ये सर्पाः आस्तिकेन च रक्षिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा प्रलये चैव ये सर्पाः कर्कोटप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा धर्मलोके च ये सर्पाः वैतरण्यं समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा ये सर्पाः पर्वतीर्थेषु दरीसन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा ग्रामे वा यदि वारण्ये ये सर्पाः प्रचरन्ति हि नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा रसातले च ये सर्पा अनन्ताद्या महाबलाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा ॐ ब्रह्मलोके च ये सर्पाः शेषनागपुरोगमाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा रुद्रलोके च ये सर्पास्तक्षक प्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा खाण्डवस्य तथा दाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पसत्रे च ये सर्पाः आस्तिकेन च रक्षिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा प्रलये चैव ये सर्पाः कर्कोटप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा धर्मलोके च ये सर्पाः वैतरण्यं समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा ये सर्पाः पर्वतीर्थेषु दरीसन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा ग्रामे वा यदि वारण्ये ये सर्पाः प्रचरन्ति हि नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा रसातले च ये सर्पा अनन्ताद्या महाबलाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा